కొంతమూరు శ్రీ యోగాంబ సమేత శ్రీ కామకోటేశ్వర స్వామి దేవాలయంలో యాగ సంకల్పంతో ప్రతిష్ఠా మహోత్సవాలు ఘనంగా ప్రారంభించారు. రాజమహేంద్రవరం రూరల్ కొంతమూరు కాతేరు రోడ్లో యోగాంబ సమేత శ్రీ కామకోటేశ్వర స్వామి దేవాలయంలో శిఖర జీవధ్వజ నవగ్రహ సహిత పంచాయతన ప్రతిష్ఠా మహోత్సవానికి శుభారంభం చేశారు. కంచిపీఠం ఆస్థాన సిద్ధాంతి లక్కవాజుల సుబ్రహ్మణ్య సిద్ధాంతి నేతృత్వంలో ఏర్పాటు చేసిన కార్యక్రమానికి మహామహోపాధ్యాయ విశ్వనాథ గోపాలకృష్ణ శాస్త్రి, డాక్టర్ టివి నారాయణరావు, వేలూరి బాలాజీ, కాకరపర్తి రామారావు, స్వర్గీయ డాక్టర్ నూకల వెంకట్రావు కుమార్తె గంటివల్లి, చల్లా ప్రవీణ్, ప్రముఖ పురోహితులు గూడపట్టి సూర్యబాబు తదితరులు హాజరయ్యారు. జగద్గురు శ్రీ శంకరాచార్య శ్రీ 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 శంకర విజయేంద్ర సరస్వతి మహాస్వామి, శ్రీ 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 సత్య చంద్రశేఖరేంద్ర సరస్వతి స్వామి వార్ల దివ్య ఆశీస్సులతో ఈ నెల 24వ తేదీ బుధవారం యోగాంబ సమేత శ్రీ కామకోటేశ్వర స్వామి వారి స్థిర ప్రతిష్ఠ మహోత్సవం నిర్వహిస్తారు. డాక్టర్ నూకల వెంకట్రావు, నూకల మాణిక్యాంబ దంపతుల కుమారులు, కుమార్తె, కుటుంబ సభ్యులు కలిసి నిర్మాణం చేసిన ఈ ఆలయాన్ని శ్రీ కంచి పీఠానికి ధారదత్తం చేశారు. సకల భువన చక్ర ప్రతిష్టాపక శ్రీ చక్ర ప్రతిష్ఠా విఖ్యాత కిశోలంకృతానాం నిఖిల భాషండ షండ కంటకోద్ఘాటనేన విశదీకృతవేద వేదాంత మార్గ షణ్మత ప్రతిష్టాపక జగద్గురు శ్రీమత్ శంకర భగవత్పాదాచార్యాణాం अधिष्ठाने सिंहासनाभिषिक्ता श्री सुदर्शन महादेवेन्द्र सरस्वती वर्या श्रीमच्छंकर विजयेन्द्र सरस्वती श्रीपादानां तदन्तेवासि वर्या श्रीमन्तरूपिणं श्रीचन्द्रशेखर गुरुं प्रणमामि मुदान्वहं। परित्यज्य मौनं रटाधस्थितं च व्रजन् भारतस्य प्रदेशात् प्रदेशं मधुस्यन्ति वाचा जनान् धर्ममार्गे नयन् श्री जयेन्द्रो गुरुर्भाति चित्ते नमामि शङ्करान् वाक्य विजयेन्द्र सरस्वतीं श्रीगुरुं शिष्टमार्गानुनेतारं सन्मतिप्रदं सत्यनारायण यः परः स महेश्वरः। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवेनादि भवे भवस्व मां भवोद्भवाय नमः। वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय हवामहे सखाय इन्द्रमूतये। ॐ नमः शम्भवे तमयो भवे नमः शङ्कराय तमयस्कराय तयोष्णोरराटमसि विष्णोः पृष्ठमसि विष्णोश्चन्द्रेस्तो विष्णोस्योरसि विष्णोर्ध्रुवमसि वैष्णवमसि विष्णवेत्वा सम्पत्तिशत्रवः इन्द्र इव वृत्रः तिष्ठ अवः क्षेत्राणि सञ्जयन्नो इन्द्र एनमधिहणस्पतिः राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम्। ग्रहाणामत्यन्त शुभानुकूल्यता फलसिद्धिरस्तु। मह्यं वातः पवतां कामे अस्मिन् मयि देवात्र विनमायं विश्वे देवासो अधिवोचता मे देवी देवी नारायण नमोऽस्तुते। श्रीनारायणाभ्यां नमः। महेश्वराभ्यां नमः। वाणी हिरण्यग्रहाणामत्यन्त शुभानुकूल्यता फलसिद्धिरस्तु। भारतवर्षे भरतखण्डे अस्मिन् वर्तमान व्यवहारिकान्द्रमानेन श्री पराभवनाम इदावत्सरे उत्तरायणे दक्षिणायने ग्रीष्मर्तौ श्रीमद् अखिलाण्डकोटि ब्रह्माण्ड नायकस्य देवदेवात्मकस्य जगत्कुटुम्बिनः जगद्रक्षणार्थम् अवतीर्णस्य परशुगोत्रोद्भवस्य पञ्चायतनसेति योगाम्बा समेत।